ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 16 पाठः गतपाठः प्रवृत्तः। तस्मिन् 16 पाठे वयम् आदौ तु अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रस्थविचारं कृतवन्तः। तत्र अट्कुप्वाङ्नुं व्यवायेपि इत्यस्मिन् सूत्रे आङ्ग्रहणं कुतः, किमर्थम् आङ्ग्रहणं कृतं वर्तते इति चेत् तत्र पदव्यवायेपि इति निषेधस्य बाधो भवतु तदर्थम् आङ्ग्रहणं कृतं वर्तते। तेन पर्याणद्धम् इत्यस्मिन् उदाहरणे परिणद्ध इत्यनयोः मध्ये आङ्रूपेण पदेन अथवा आङ्रूपेण पदेन यदि व्यवधानं कृतं भवति तर्हि अपि पूर्वपदस्थान्निमित्तात् परतः विद्यमानस्य नकारस्य ऋणत्वं भवति इति एतदर्थं सूत्रे आङ्ग्रहणं कृतं वर्तते, यस्य च अनुवर्तनम् उपसर्गादसमासे पिणोपदेशस्य इत्यत्र भवति। ततः तत्र पर्याणद्धम् इत्यादिषु णत्वं सिद्ध्यति। ततः परं प्रकृते नुं ग्रहणस्य चारितार्थ्यविषये अपि चिन्तनं कृतम्। तत्र पूर्वपक्षिणा उक्तं यत् नुं ग्रहणम् अनुस्वारोपलक्षणार्थं वर्तते। एवं खलु? तर्हि तत्र अनुस्वारस्य तु अट्सु एव अन्तर्भावः भवति खलु, अट् प्रत्याहारे। अतः अड्ग्रहणेन एव नुमः सकाशात् लब्धेन अनुस्वारेण व्यवधाने कृते सति अट्कुवाङ्नुं व्यवायेपि इत्यत्र अड्ग्रहणेन एव णत्वं सिद्धं भविष्यति तस्मिन् प्रयोगे। तृङ्हणं बृह्मणम् इत्यादयः प्रयोगाः दृष्टाः। अतः प्रकृते नुमः ग्रहणस्य अपेक्षा एव भोः नास्ति। अतः तस्य परित्यागः कर्तुं शक्यते। तस्य ग्रहणं न क्रियते चेदपि हानिर्नास्ति इति सिद्धान्तः पठितः। तत्र मूले एव उक्तं तच्चाकर्तुं शक्यं, नाम तत् अकर्तुं शक्यं, तत् न क्रियते चेदपि चलति, न क्रियते चेदपि शक्यते इति। अयोगवाहानाम् अट्सु उपदेशत्वात् इति, नाम अयोगवाहः अस्ति कः? अनुस्वारः। अतः अयोगवाहानां तु अट्सु उपदेशः कृते एव अस्ति। समीचीनं। ततः तत्र अयोगवाह शब्दस्य व्युत्पत्तिः अपि अस्माभिः विशेषेण दृष्टा। न विद्यते योगः वर्णसमाम्नायेषु येषां ते अयोगाः वाहयन्ति प्रयोगान् ते वाहाः अयोगाश्च इमे वाहाश्च अयोगवाहाः। एवं रीत्यापि तत्र विग्रहः दृष्टः, विशिष्टः विग्रहः अयोगवाह शब्दस्य। येषाञ्च अयोगवाहानां चर्चा अस्माभिः तत्र पूर्वं सन्धिप्रकरणे लक्षिता। तत्र सामान्येन व्युत्पत्तिः उक्ता आसीत्, विशेषेण अत्र उक्ता मूले। सम्यक्। एवञ्च अट्कुपाङ्नुं व्यवायेपि इति णत्वव्यवस्था एतेन व्याजेन रसाभ्यां नोणः समानपदे इति सूत्रं यदग्रे पठिष्यते तस्य सूत्रस्य तद्सूत्रगता च व्यवस्था अपि अस्माभिः अत्र ज्ञाता।
ततः परं रामान् इत्यत्र अट्कुमाङ्गनं व्यवायेपि इत्यस्मै सूत्राय सर्वाणि यानि निमित्तानि अपेक्षितानि तानि सर्वाणि अपि अस्माभिः तत्र दृष्टानि। सत्सु तेषु निमित्तेषु प्रकृते अपि नकारस्य णकारादेशः सम्प्राप्तः, परन्तु सः नापेक्षितः इति कृत्वैव तत्र तस्य निषेधः अपि पठितः पदान्तस्य नस्यणत्वं न स्यात्। अतः रामान् इति प्रयोगः तत्र अपेक्षितः अभीष्टः प्रयोगः एव लभ्यते। अन्यथा रामाणु इति णत्वयुक्तः प्रयोगः भवति स्म। समीचीनं। ततः अनन्तरं तृतीया विभक्तेः आरम्भः कृतः। रामशब्दः भवति, ततः टा प्रत्ययः तृतीया विभक्तेः एकवचने भवति। तस्य टा इति प्रत्ययस्य टित्करणे नाम तत्र टकारानुबन्धयोजने प्रयोजनं तु तत्र टाङ्गसिंसामिनात्स्याः द्वितीयाटौ स्वेनः इत्यादिषु दृश्यते इति च उक्तं। सम्यक्। गतपाठस्य अन्ते व्याख्यायाः च पङ्क्तिः इत्थम् अस्माभिः पठिता। राम इति स्थिते अङ्गकार्यं विधास्यन्नङ्गसंज्ञामाह। नाम रामटा इत्यत्र अङ्गकार्यं किमपि अग्रे वक्ष्यते। सम्यक्। तदर्थम् अङ्गसंज्ञा विधायकं सूत्रम् अग्रे उच्यते। समीचीनम्। एतावान् विषयः अस्माभिः गते पाठे पठितः श्रुतः। अधुना अजन्तपुल्लिङ्गप्रकरणस्यास्य 17 पाठः भवति तत्र आरब्धः। सूत्रम् अत्र अस्माभिः आरभ्यते। सूत्रं च भवति एवं। यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेङ्गम् इति भवति। सम्यक्। सूत्रे आदौ विद्यमानानि पदानि कति वर्तन्ते, कथं पदच्छेदः अत्र वर्तते इति वयम् अधुना पश्यामः। तत्र यस्मात् प्रत्ययविधिस्तदादि इति उक्तं। प्रथमं पदं वर्तते यस्मात् इति। पञ्चमी विभक्तिः वर्तते। एकवचनं च तत्र भवति। सम्यक्। तदनन्तरं प्रत्ययविधिः इति द्वितीयं पदं वर्तते। सम्यक्। प्रथमा विभक्तेः एकवचनम् अत्र भवति। तृतीयं पदं वर्तते तदादि इत्यपि प्रथमा विभक्तेः एकवचनम् अस्ति। चतुर्थं पदं भवति प्रत्यये इति। प्रत्यय इति शब्दस्य सप्तमी विभक्तेः एकवचनं भवति प्रत्यये इति। तदनन्तरम् अङ्गम् इति पञ्चमं पदं भवति। एवं खलु? तदादि प्रत्यये एवम् अङ्गं पञ्चमं भवति इति। एतावन्ति पदानि अस्मिन् सूत्रे वर्तन्ते। अत्र समस्तपदम् एकं वर्तते। किं? प्रत्ययविधिः। एवं खलु? तस्य विग्रहः कथं कर्तव्यः? प्रत्ययस्य विधिः प्रत्ययविधिः इति। सम्यक्। प्रकृतसूत्रं प्रति विशेषेण किमपि स्वीकर्तव्यं गतसूत्रात् इति नास्ति। सूत्रे एव समग्रः सूत्रार्थः सन्निहितः वर्तते। सम्यक्। व्याख्याता कथं विचारेषु प्रवेशयन्नस्ति तद्द्रष्टव्यम्। अत्र गभीराः विचाराः अग्रे भविष्यन्ति।
मूले अपि मूलमादाय व्याख्यासु अपि। नाम सरलविचारापेक्षया किञ्चित् चिन्तनपराः विचाराः अत्र अस्माभिः कर्तव्याः वर्तन्ते। अतः आदौ एव अहं सरलतया अत्र किञ्चित् वक्तुम् इच्छामि। तत्र राम टा इत्यस्य आ इति अवशिष्यते। राम आ इत्यवस्थायाम् अस्य आ इत्यस्य स्थाने इनादेशः कर्तव्यः वर्तते। तदर्थम् अग्रे सूत्रं पठिष्यामः। टाङसि ङसाम्मिनात् स्याः इति। एवं खलु? तस्य अर्थः सद्यः अधुनैव दृश्यताम् एकवारम्। अग्रे सविधेव अस्ति सूत्रम्। किमस्ति? कः अर्थः अस्ति? अकारान्तात् अङ्गात् टादीनां क्रमात् इनादयः आदेशाः स्युः इत्युच्यते। तस्य सूत्रस्य अर्थे अङ्गात् इति आगतम्। परन्तु कीदृशम् अङ्गम् अपेक्षितम्? अकारान्तम् अङ्गम् अपेक्षितं। परन्तु अङ्गं नाम किम् इत्येव वयम् इदानीं यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इत्यनेन सूत्रेण ज्ञास्यामः। सम्यक्। यद्यपि सरलतया वयं जानीमः अपि यस्मात् प्रत्ययः विधीयते अथवा यस्याः प्रकृतेः प्रत्ययः विधीयते। शब्दरूपा प्रकृतिः वा धातुरूपा प्रकृतिः वा सा प्रकृतिः अङ्गम् इति उच्यते। यथा रामशब्दात् सुप्रत्ययः खलु क्रियते, तर्हि राम इति शब्दः अङ्गम् इत्युच्यते। तत् पठनीयम् अस्ति अस्माभिः। परन्तु शास्त्रानुशासनम्, अस्माकं शब्दानुशासनपरकमिदं शास्त्रं यद् व्याकरणशास्त्रं, तत्र अन्यविधाः अपि व्यवस्थाः एतेन अङ्गविधानेन युक्ताः वर्तन्ते इति कृत्वा सर्वेपि अङ्गसम्बद्धाः विचाराः अथवा अस्य अङ्गस्य स्वरूपम् अस्माभिः सूक्ष्मतया अत्र वर्तते ज्ञातव्यं। सम्यक् भवतु नाम इति संक्षेपेण मया उक्तम्। इदानीं वयं व्याख्यातारं पश्यामः, व्याख्यानम् अनुसरामः, सर्वान् अपि विचारान् मूलम् आदाय अग्रे गच्छामः यथा यथा व्याख्याता अस्मान् नयन् अस्ति। समीचीनं। कथयति यस्मादिति कथयति प्रकृतिभूतादित्यर्थः। नाम प्रकृतिः आरम्भादेव वदन्नस्मि। व्याकरणे अथवा संस्कृतव्याकरणे शब्दानां विषये, शब्दानाम् अन्वाख्यानसन्दर्भे द्विविधा प्रकृतिः स्वीक्रियते। धातुप्रकृतिः, शब्दप्रकृतिश्च। सम्यक्। यतः धातोः अपि प्रत्ययः विधीयते, शब्दात् अथवा प्रातिपदिकादपि प्रत्ययः विधीयत एव। सम्यक्। तर्हि किं कथयति? प्रकृतिभूतात् इत्यर्थः। यथा रामशब्दात् टा अथवा सुप्रत्ययः, तर्हि प्रकृतिः का इति चेत् राम इति प्रकृतिः। सम्यक्। आरभते। एकवारं सूत्रार्थं पठित्वैव आगच्छामः। पश्यन्तु मूले किं? यः प्रत्ययः यस्मात् क्रियते, अथवा यः तत्र सन्धिं कृत्वा उक्तवान् अस्ति प्रत्ययो इति। कुतः? अग्रे हश् अस्ति। हषि च इति भवन्तः स्मरेयुः। यः प्रत्ययो यस्मात् क्रियते तदादिशब्दस्वरूपं तस्मिन् प्रत्यये परे अङ्गसंज्ञं स्यात् इति। वस्तुतः अस्य सूत्रस्य सरलः अर्थः कः? उक्तः एव पूर्वं मया। यस्मात् प्रत्ययः क्रियते तस्य अङ्गसंज्ञा भवति। प्रत्ययस्य न, यस्याः प्रकृतेः प्रत्ययः क्रियते सा प्रकृतिः अङ्गसंज्ञिका भवति, अङ्गसंज्ञा तस्याः भवति इति, अथवा अङ्गम् इति तदुच्यते इति। एवं खलु? अतः किं कथयति चेत् पश्यन्तु। यः प्रत्ययः इति एकवारं सूत्रार्थः दृष्टः अस्माभिः। इदानीं व्याख्यानम् अनुसरामः।
यच्छब्दान्तराध्याहारस्तु प्रत्यासत्तिलब्धः इति। नाम यः प्रत्ययः इति तु सूत्रेणोक्तं खलु। सूत्रे तु किमुक्तं? यस्मात् प्रत्ययविधिः तदादिप्रत्यये अङ्गम् इति खलु उच्यते सूत्रे तु। तर्हि सूत्रे तु एवं न उक्तं, नाम यः प्रत्ययः यस्मात्, तर्हि तत्र यच्छब्दः यः उक्तः वर्तते सूत्रार्थकरणसमये, यः प्रत्ययः यस्मात् क्रियते सः प्रत्यासत्या लभ्यते। प्रत्यासत्तिः नाम प्रकरणानुरोधेन, प्रसंगानुरोधेन अथवा प्रकृते प्रकृतिप्रत्ययोः सामीप्यवशात्। प्रत्यासत्तिः इत्यस्य एकः अर्थः सामीप्यम् इत्यपि भवति, अथवा विशिष्टस्य अर्थस्य सम्प्राप्तिः इत्यपि भवति। तर्हि प्रकृते यः प्रत्ययः इति अर्थः, यस्मात् प्रत्ययः, यस्मात् प्रत्ययविधिः इति खलु उक्तं। तर्हि प्रत्ययविधिः नाम यः कोऽपि कश्चन प्रत्ययः इति प्रत्यासत्या लभ्यते। नाम प्रकृते प्रसङ्गद्वारा लभ्यते। इतोपि यदि सरलतया कथयामि तर्हि कस्माच्चित् प्रत्ययः विधीयते, प्रत्ययः तस्य समीपस्थः भवति, अतः समीपस्थः तत्र प्रत्ययः एव अत्र कथयितुम् इष्टः इति कृत्वा तस्य कृते यः प्रत्ययः इति सरलतया प्रतिपादनाय मूले आरब्धवान्, यः प्रत्ययः इति अभिप्रायः। ततः कथयति सः च यस्मात्, मूले नाम एकैकस्यापि अर्थं कथयन् अस्ति। मूले किम् उक्तवान्? यः प्रत्ययः यस्मात् नाम सः प्रत्ययः यस्मात्, यस्य प्रत्ययस्य विधिः तस्मिन् प्रत्यये, नाम यस्मात् यः प्रत्ययः क्रियते नाम यस्य प्रत्ययस्य विधानं क्रियते, विधिर्नाम विधानं, यस्य प्रत्ययस्य विधानं क्रियते तस्मिन् प्रत्यये नाम तादृशप्रत्यये परतः तदादेः सः नाम तस्य प्रत्ययस्य आदौ यः वर्तते तत्सहितस्य तदादेः अङ्गसंज्ञा इत्यर्थलाभाय इति। एवं खलु? नाम सः च यस्मात् यस्य प्रत्ययस्य विधिः तस्मिन् प्रत्यये, नाम तस्मिन् प्रत्यये परतः, नाम सः प्रत्ययः यस्माद् विहितः भवति, सः प्रत्ययः यस्मात् परतः भवति, तदादेः नाम तस्य प्रत्ययस्य आदिः यः वर्तते। एवं खलु? रामशब्दात् सुप्रत्ययः विधीयते, तर्हि सुप्रत्ययस्य आदिः कः? अथवा टा प्रत्ययः विधीयते, टा प्रत्ययस्य आदिः कः? राम इति। एवं खलु? तस्य अङ्गसंज्ञार्थलाभाय इति, नाम तस्य अङ्गसंज्ञा भवतु इति एतादृशस्य अर्थस्य सम्प्राप्त्यै यः प्रत्ययः नाम यस्मात् प्रत्ययविधिः इति ग्रहणं तत्र कृतं। नाम इति एतद् वक्तुं तत्र यस्मात् प्रत्ययविधिः इति उक्तम् इत्यर्थः। यस्मात् प्रत्ययः क्रियते तत् प्रकृतिस्वरूपम् अङ्गसंज्ञां लभते इत्यर्थः। कथयति तत् प्रकृतिरूपम् आदिः यस्य तत् तदादि। तदादि इति शब्दस्य अर्थं बोधयति। किं कथयति पश्यन्तु। तत् खलु, अर्थात् प्रकृतिरूपं रामशब्दात् सुप्रत्ययः अथवा टा प्रत्ययः खलु विधीयते। तर्हि प्रकृतिरूपं यद् वर्तते तत् आदिः यस्य, तत् यस्य आदिः वर्तते तत् तदादि नपुंसकलिङ्गे गृहीतं वर्तते। नाम तत् प्रकृतिरूपं यद् वर्तते तद् प्रकृतिरूपम् इति नपुंसकलिङ्गे खलु। अतः तदादि इत्यनेन प्रकृतिरूपं यस्य प्रत्ययस्य आदि भवति तत् तदादि इत्युच्यते। एवं खलु? यथा सु, रामशब्दात् सु, राम इति आदौ वर्तते, अतः तस्य तदादित्वम् इति सङ्गच्छते। सम्यक्। अग्रे कथयति नपुंसक
वशात् नपुंसकवशात् शब्दस्वरूपम् इत्यध्याहार्यम् इति। कथं सूत्रार्थः कृतः वर्तते, कथं सूत्रार्थः अत्र लब्धः वर्तते, तत्तत् सर्वमपि कथयन् अस्ति। किं कथयति? नपुंसकवशात् नाम प्रकृते तदादिति शब्दः नपुंसकलिङ्गे श्रूयमाणः वर्तते सूत्रे। अतः तन्नपुंसकलिङ्गत्वमादाय प्रकृते शब्दस्वरूपम् इति अध्याहार्यं नाम शब्दस्वरूपम् इत्यस्य अध्याहारः कर्तव्यः। अतः एव तत्र मूले उक्तं खलु, पश्यन्तु, यः प्रत्ययः यस्मात् क्रियते तदादिशब्दस्वरूपम् इति। तदाह किमः तदादिशब्दस्वरूपम् इति तद्मूले उक्तमेव, एवं खलु, अग्रे च उक्तवानपि खलु। किं तस्मिन् प्रत्यये परतः नाम सः प्रत्ययः यदा परतः भवति अङ्गसंज्ञं स्यात्। सम्यक्, तस्य अङ्गम् इति संज्ञा भवति इति। सम्यक्, तर्हि एतावता विशिष्टेन सूत्रार्थेन अथवा एतावता विवरणेन तदेव ज्ञातम् अस्माभिः। किं यद्भोः यस्मात् प्रत्ययः क्रियते अथवा यस्मात् शब्दस्वरूपात्, तच्छब्दस्वरूपं धातुरूपं वा भवतु, तच्छब्दस्वरूपं प्रातिपदिकरूपं वा भवतु, तस्य अङ्गम् इति संज्ञा भवति। एतावत् ज्ञातमस्ति, तावदेव। अग्रे कथयति प्रकृते च नाम रामटा रामशब्दस्य प्रकृतिमात्रस्य तदादित्वं व्यपदेशिवद्भावात् बोध्यम् इति। एवं खलु, किमुक्तं? यः प्रत्ययः अस्मात् क्रियते तदादिशब्दस्वरूपं, यस्मात् प्रत्ययः क्रियते तत् प्रकृतिस्वरूपं यद् वर्तते तत् तस्य आदि भवेत्, तस्य आदिः स्यात् इति। एवं खलु उक्तं खलु, नाम सः यस्मात् यस्य प्रत्ययस्य विधिः तस्मिन् प्रत्यये तदादेः अङ्गसंज्ञा इति अर्थलाभः इति खलु। ततः पूर्वं तदादित्यस्य विग्रहः कृतः खलु, तत् अर्थात् प्रकृतिरूपम् आदिः यस्य। एवं खलु, तर्हि प्रकृते कथयति नाम रामशब्दस्य प्रकृतिमात्रस्य तदादित्वं, रामशब्दः प्रकृतिमात्रभूतः यः वर्तते तस्य तदादित्वं तु व्यपदेशिवद्भावात् बोध्यं, नाम व्यपदेशिवद्भावात् तद् स्वस्य एव आदित्वं भजते, स्वस्य एव मध्यत्वं, स्वस्य एव अन्त्यत्वं च भजते इति। एवं खलु, यतः तदादि इति शब्दस्य यदि एवं यः विग्रहः अस्माभिः कृतः एव, किं तत् प्रकृतिरूपम् आदिः यस्य तत् तदादि। एवं खलु, तर्हि एतावता किम् उच्यते नाम प्रकृतेः आदिः न इति न उच्यमानम् अस्ति, परन्तु तत् प्रत्यये परतः तत् शब्दस्वरूपं यस्य आदिः वर्तते तस्य अङ्गसंज्ञा भवति। तर्हि प्रत्यये परतः रामशब्दः कस्य आदिः वर्तते? सः तु कस्मादपि आदौ न श्रूयते, सः तु प्रत्ययस्य एव आदौ श्रूयते। आम्, रामशब्दः प्रत्ययं विहाय अन्यस्य कस्यचित् आदिः भवतु इति यदि उच्येत तर्हि तु कथं सम्भवति? न सम्भवति खलु। राम इति एकः एव खलु तत्र शब्दः वर्तते, अतः सः रामशब्दः स्वस्य एव आदिः भवति इति व्यपदेशिवद्भावेन उच्यमानं वर्तते। तर्हि एतावता व्याख्यातुः इङ्गितं कुत्र अस्ति नाम प्रत्ययस्य आदिः यस्मात् प्रत्ययः विहितः सः प्रत्ययस्य आदिः इति न, परन्तु प्रत्यये परतः तस्य आदिः सः स्यात्। तस्य कस्य? यस्मात् प्रत्ययः विहितः। तर्हि यस्मात् प्रत्ययः विहितः तस्य आदिः सः कथं? सः तु एकः एव तत्र वर्तते, राम इति मूलशब्दरूपः एव खलु तत्र वर्तते। तथापि सः आदिः कस्यचित् प्रतिपादनीयः एव इति कृत्वा तत्र तदादिविधिः आश्रियते, नाम रामशब्दः व्यपदेशिवद्भावेन स्वस्य एव आदिः भवति। अत्र किं प्रयोजनम् इति तु अग्रे कदाचित् ज्ञायेत। नाम अत्र भ्रमं न प्राप्नुवन्तु। अत्र एतादृशः भ्रमः स्वाभाविकः। कः? पुनः वदामि,
भोः सु इति प्रत्ययस्य आदिः अतः तदादिः इति वा अथवा सुसहितस्य आदिः तदादिः इति वा अथवा सुप्रत्यये परतः राम इति शब्दः तदादिः इति उच्यमानः वर्तते वा कस्य तदादिः इति अतः तत्र तदेव उक्तवान् खलु प्रकृते नाम रामटा इत्यवस्थायां रामशब्दस्य प्रकृतिमात्रस्य तदादित्वं व्यपदेशिवद्भावेन बोध्यम् एवं खलु सः आदिः यस्य अत्र वस्तुतः विचारः सः आदिः यस्य सः तदादि नाम प्रत्ययसहितस्य अत्र तदादित्वं गम्यते एतादृश विग्रहे यथा सः अन्ते यस्य सः तदन्तः तर्हि तद् विशेषणसहितस्य तदन्तत्वं खलु गृह्यते वा न वा तद्वद् प्रकृते अपि सः आदिः यस्य नाम राम इति प्रकृतिभूतं रूपम् आदिः यस्य यस्य कस्य सुप्रत्ययस्य अथवा टा प्रत्ययस्य तर्हि टा सहितस्य तदादित्वं भविष्यति खलु वा न वा टापि तस्मिन्नेव अन्तर्भवति तर्हि टा सहितस्य यदि आदित्वं तर्हि प्रत्ययः परतः क्व आगतः परतः तु प्रत्ययः नास्ति एव इति चेत् तत्र अतः एव उच्यते टा प्रत्यये परतः रामशब्दः अत्र व्यपदेशिवद्भावेन तदादित्वं भजते नाम प्रत्ययस्य आदित्वं भजते इति अन्यथा प्रत्ययसहितस्य तदादित्वं भवति स्म इति कश्चन विचारः अत्र उक्तः वर्तते सद्यः अत्र अधिकः भ्रमः न भवतु इति कृत्वा मनसि एतदेव स्थापयन्तु सुप्रत्ययस्य आदि वर्तते इदं शब्दस्वरूपं राम तत्तदादिशब्देन ग्राह्यं तावदेव एतावत्तु स्पष्टः विषयः जायते एव खलु अस्तु अग्रे कथयति किं कथयति ननु यस्मात् प्रत्ययविधिः तदङ्गम् इत्येवास्तु यस्मात् प्रत्ययविधिः सूत्रमित्थमेव उच्यते तत्र सूत्रम् एतावदेव उच्यतां कियत् यस्मात् प्रत्ययविधिः प्रत्यये अङ्गम् तदादिग्रहणेन किं प्रयोजनं तदस्ति उच्यमानं यस्मात् प्रत्ययविधिः तदङ्गम् इत्येव अस्तु किमादिग्रहणेन अर्थात् तदेव प्रकृते तदङ्गम् इत्येव उक्त्वा समाप्यताम् आदिग्रहणं कुतः तदादि इति यदुच्यमानं वर्तते तस्य किं प्रयोजनं किमर्थं तदुच्यमानं वर्तते तदेव तस्य प्रयोजनमुच्यते किं भवामीति मूले पश्यन्तु तदादिग्रहणस्य नाम आदिग्रहणस्य प्रयोजनमस्ति भोः तदादि इत्यत्रापि आदिग्रहणं यत् कृतं वर्तते तस्य प्रयोजनमस्ति किं प्रयोजनमस्ति इति चेत् इदं पश्यन्तु अधुनैव या जिज्ञासा पूर्वं जाता खलु प्रत्ययसहितस्य तत्र अङ्गत्वं स्यात् तदादि इत्यस्य यदा वयं विग्रहं कुर्मः सः आदिः यस्य तर्हि तत्र उच्यते भोः टा इति टा सहितस्य अत्र अङ्गत्वं न भवति परन्तु व्यपदेशिवद्भावेन टा प्रत्यये परतः राम इत्यस्य एव तदादित्वं भवति नाम राम इति तस्य स्वस्य एव आदौ तिष्ठति अतः तदादित्वं गृह्यते तर्हि तादृशप्रत्ययसहितस्य अपि क्वचित् अङ्गत्वम् अपेक्षितं परन्तु प्रातिपदिकेषु न प्रातिपदिकानां सन्दर्भे न क्रियापदसन्दर्भे तद् अग्रिमं विचारं किञ्चित् श्रुत्वा बुद्धौ अवधार्य ततः परं तदादिग्रहणस्य प्रयोजनं स्फुटं भविष्यति मूले उक्तं किमुक्तं पश्यन्तु भवामि भविष्यामि इत्यादौ विकरणविशिष्टस्य अङ्गसंज्ञार्थं तदादिग्रहणम् इति प्रयोगः वर्तते भवामि
एवं खलु अपरश्च प्रयोगः वर्तते नाम क्रियापदाख्यः प्रयोगः भविष्यामि मूलस्यैव अर्थं सामान्यतया पश्यन्तु भवामि भविष्यामि इत्यादौ विकरणविशिष्टस्य अङ्गसंज्ञार्थं नाम विकरणसहितस्य अङ्गसंज्ञार्थं तदादिग्रहणं नाम तदादिग्रहणं तत्र भवति। विकरणं नाम विकरणप्रत्ययः प्रतिगणं नाम गणाः के भवादयः ये दशगणाः वर्तन्ते तत्र प्रतिगणम् एकः विशिष्टः विकरणप्रत्ययः खलु विहितः भवति वा न वा? तर्हि प्रतिगणं तत्र यथा भुवादिगणे कः विकरणप्रत्ययः शप्, अदादिगणे तु तस्य लोपः भवति एवं खलु। क्रियादिगणे कः श्ना, तुदादिगणे कः शः, रुधादिगणे कः श्नम् एवं खलु। चुरादिगणे कः अणिच् एवं रीत्या विकरणप्रत्ययाः खलु भवन्ति। तद्वत् प्रकृते अपि भुवादिगणेपि विकरणप्रत्ययः वर्तते शप् इति। तस्य केषुचित् लकारेषु बाधः भवति, तस्य स्थाने अन्यः विकरणप्रत्ययः भवति। तर्हि मूलपङ्क्तिम् आदौ पश्यन्तु, व्याख्यापूर्वकं प्रयोगपूर्वकं तु वयं पश्चात् चर्चां कुर्मः। किं कथयति? भवामि भविष्यामि इत्यादौ विशिष्टस्य नाम सहितस्य अर्थात् विकरणसहितस्य अङ्गसंज्ञार्थं नाम अङ्गसंज्ञा भवतु इति एतदर्थं तदादिग्रहणं नाम तदादिग्रहणमत्र कृतं वर्तते इति। नाम भूधातोः तदेव इदानीं व्याख्यातारम् अनुसरामः, सः बोधयिष्यति सर्वं। भूधातोः लट् भवति भवामि इति रूपं साधनीयम् आदौ, ततः परं भविष्यामि इत्यत्र विचारः अपि तत्रापि कर्तव्यः। भूधातोः लट् मिप् नाम लटः स्थाने मिप् भवति। उत्तमपुरुषः वर्तते खलु भवामि इत्यत्र एकवचनं च एवं खलु। भूधातोः लट् मिप् का स्थितिः जाता? भूमि, मिपः मि अवशिष्यते। तदनन्तरं कर्तरि शप् इत्यनेन शप् इति विकरणप्रत्ययः भवति। भू अ मि सम्यक् विकरणसंज्ञः शप् इति उक्तमेव। अत्र अवधानं कुर्वन्तु। विकरणप्रत्ययः कः अस्ति अत्र? शप्। का स्थितिः जाता? शपः अ अवशिष्यते इति जानीमः। का स्थितिः जाता? भू अ मि सम्यक्। अग्रे उच्यते गुणावादेशौ नाम भू इत्यत्र यः ऊकारः अस्ति तस्य ऊकारस्य स्थाने सार्वधातुकार्धधातुकयोः इत्यनेन गुणः भवति। का स्थितिः जायते? भो अ मि अवादेशौ इति कथयति। नाम अवादेशोऽपि भवति केन? एचो यवायावः इत्यनेन। का स्थितिः जायते? भव क्षन्तव्यः भ अव अ भव मि सम्यक् कथयति। अतो दीर्घो यञ् इति भव इत्यस्य इत्यङ्गस्य दीर्घः सम्यक्। नाम अतो दीर्घो यञ् इति सूत्रस्य कः अर्थः? अदन्तस्य अङ्गस्य दीर्घः स्यात् ञञ् परतः नाम ञञ् प्रत्याहारस्थः शब्दः यदा परतः भवति तदा सम्यक्। तर्हि प्रकृते अदन्तम् अङ्गं किं? तत्र अवधानं कुर्वन्तु। भव इति अस्ति अदन्तम् अङ्गं किम्? अदन्तम् अङ्गं ञयादिः परतः कः वर्तते? मि इति वर्तते। तस्य आदौ मकारः अस्ति खलु। अतः तादृशे यञादौ परतः अदन्तस्य अङ्गस्य अस्य तत्र दीर्घः भवति सम्यक्। भवामि इति रूपं सिद्धं भवति। तदेव कथयति अग्रे भवामि इति रूपम् इति एवं खलु। अग्रे कथयति तथा नाम यथा एतत् तथैव अन्यदपि रूपं वर्तते। भूधातोः लृट् सम्यक् मिप्
नाम लृटः मिप् अर्थात् उत्तमपुरुषस्य एकवचने मिप् भवति लृटस्थाने। स्यतासि लुलुटोः इति विकरणसंज्ञः स्यः। स्यतासि लुलुटोः इत्यनेन सूत्रेण तत्र शपं प्रबाध्य स्य इति विकरणप्रत्ययः भवति। का स्थितिः जायते? भू स्य मि इडागमः, भू इ स्य मि गुणः धातोः ऊकारस्य स्थाने ओकारः सार्वधातुकारधातुके इत्यनेन भो इ स्य मि अवादेशौ अर्थात् अवादेशः अपि भवति। गुणस्तु जातः, अवादेशः अपि। भव इ स्य मि भविष्य मि षत्वम् आदेशप्रत्यययोः इत्यनेन भविष्य मि। पुनः अत्रापि पश्यन्तु, अतो दीर्घो यञ् कथयति इति भविष्य इत्यङ्गस्य दीर्घः अत्रैव अस्ति। अत्रैव अवधानं कर्तव्यं। यथा उपरि उक्तं खलु, भवमि इत्यत्र भव इति अङ्गस्य दीर्घः इति उपरि उक्तं, तदत्र भविष्य इति अङ्गस्य दीर्घः किं रूपं भवति? भविष्यामि इति रूपम्। एवं खलु कथयति। अत्र आदिग्रहणाभावे वयं किं विचारयन्तः स्मः? सूत्रे आदिग्रहणं किमर्थं, तस्य अपेक्षा अस्ति वा न वा इति। तर्हि उच्यते आदिग्रहणाभावे, नाम आदिग्रहणं यदि सूत्रे न क्रियेत तर्हि मिप् प्रत्यये परतः, नाम मिप् प्रत्ययः यदा परतः भवति तदा भू इति प्रकृतिमात्रस्य अङ्गसंज्ञा स्यात् खलु। नाम यस्मात् साक्षात् प्रत्ययः विहितः तस्यैव अङ्गसंज्ञा स्यात्। नाम केवलस्य भू इति उभयत्रापि प्रकृतिः का? भवामि अपि च भविष्यामि। का प्रकृतिः? भू इत्येव खलु प्रकृतिः। तर्हि तस्य एव केवलस्य अङ्गसंज्ञा स्यात्। अग्रे उच्यते भूशब्दादेव मिप् प्रत्ययविधेः। एवं खलु। यथा भूशब्दादेव, भू इति धातुशब्दरूपं यद् वर्तते तस्मादेव मिप् प्रत्ययः विहितः वर्तते। कथयति न तु भव इत्यस्य भविष्य इत्यस्य च विकरणविशिष्टस्य। सम्यक्। नाम विकरणसहितस्य भव इत्यस्य अथवा भविष्य इत्यस्य तत्र अङ्गसंज्ञा न स्यात् यदि आदिग्रहणं न क्रियेत। कुतः कथयति? ततः मिप् प्रत्ययविधेरभावात् इति। नाम मिप् प्रत्ययः यः कृतः वर्तते सः भव इत्यस्मात् न कृतः वर्तते, न च भविष्य इत्यस्मात् कृतः वर्तते। मिप् प्रत्ययस्तु भू इत्यस्मादेव कृतः वर्तते। एवं खलु। अतः तदेव कथयति ततश्च अतो दीर्घो ञञ इति मिप् प्रत्यये परतः दीर्घो न स्यात् खलु। मिप् प्रत्यये परतः इत्यनेन अदन्तस्य अङ्गस्य दीर्घः न स्यात्। कुतः? यतः भविष्य भव भविष्य इत्यनयोः अङ्गत्वं तु नास्ति एव भोः। एवं खलु। अतः आदिग्रहणं क्रियते इति उच्यते। सम्यक्। तर्हि आदिग्रहणस्य प्रयोजनमिदमेव यत् क्रियापदानां सन्दर्भे तत्र विकरणसहितस्यापि अङ्गसंज्ञा यथा स्यात् तदर्थं तत्र आदिग्रहणं कर्तव्यम्। अतः विकरणानां प्रसङ्गे अवश्यमेव विकरणसहितस्य एव अङ्गसंज्ञा वक्तव्या। यतः शप् विकरणसहितः भागः भवति भव लट्लकारे, स्य इति विकरणसहितः भागः भवति भविष्य इति लृट्लकारे। अतः अत्र अतो दीर्घो ञञ इति अङ्गाधिकारे यत् सूत्रं पठितं वर्तते येन उच्यते अदन्तस्य अङ्गस्य ञञ परतः दीर्घो भवति इति, तेन तदा एव अस्य दीर्घः कर्तुं शक्यते यदा अस्य अङ्गत्वं स्यात्। नाम अङ्गसंज्ञा
प्राप्ता स्यात् नान्यथा। अतः धातूनां सन्दर्भे केवलात् विहितात् धातोः एव प्रत्यये परतः तस्य धातोः एव अङ्गसंज्ञा न भवतु, परन्तु विकरणविशिष्टस्य विकरणसहितस्य अङ्गसंज्ञा भवतु इति एतदर्थं तत्र नाम आदिग्रहणं सूत्रे कृतं वर्तते। तस्मात् तत्रत्यापि सा व्यवस्था तत्र ज्ञाप्यते। अतो दीर्घोञि इत्यादिभिः दीर्घः अपि भवितुं तर्हि दीर्घं कर्तुमपि क्लेशो नास्ति। सम्यक् इति आदिग्रहणस्य प्रयोजनम् एतावता अस्माभिः दृष्टम्। अधुना अग्रे किं कथयति तत् पश्यामः। विधिरिति किम् इति इदानीं सूत्रे यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इति खलु उक्तं। प्रत्ययविधिः इति वक्तव्यस्य का अपेक्षा? किमर्थं वृथा गौरवं कर्तव्यं भोः? साक्षात् सूत्रमेतावदेव उच्यतां। यस्माद् यः प्रत्ययः परत्वेन श्रूयते तदादिशब्दस्वरूपं तस्मिन् प्रत्यये तदङ्गम् इत्येतावतैव सिद्धे विधिग्रहणं किमर्थम् इति प्रश्नः व्याख्याता कथयन्नस्ति। व्याख्यातुः वचनादपि पूर्वं मूले एव पश्यन्तु सूत्रं यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इति खलु उक्तं। तत्र यस्मात् प्रत्ययः तदादिप्रत्यये अङ्गं तावदेव उच्यतां। विधिः इति किमर्थं पठनीयं? विधिग्रहणेन किं पृथक्तया एव प्रत्ययस्य विधानं किमपि विशिष्टरूपेण भवति वा? तथा नास्ति खलु। प्रत्ययः इत्येव उच्यतां। तदेव व्याख्याता अपि कथयन्नस्ति। यस्माद् यः प्रत्ययः परत्वेन श्रूयते तदादिशब्दस्वरूपं तस्मिन् प्रत्यये अङ्गसंज्ञं भवति इति एतावता एव सिद्धे। नाम एतावता एव अपेक्षितस्य अर्थस्य सम्पूर्तिः अथवा प्राप्तिः भवत्येव खलु। अतः विधिग्रहणं किमर्थं? विधिग्रहणं तु व्यर्थं खलु, तस्य अपेक्षैव नास्ति खलु इति प्रश्नः। एवं खलु। तर्हि तस्य समाधानम् उच्यते। मूले पश्यन्तु। विधिः इति किं? स्त्रीयति। एतादृशेषु प्रयोगेषु अनिष्टता यथा न प्रसरेत् तदर्थं विधिग्रहणं कृतं वर्तते। इदानीं स्त्री इयति इति रूपम् आदौ कथं सिद्ध्यति? यद्यपि रूपद्वयम् अस्ति अत्र, स्त्री इति एकं पदं वर्तते, इयति इति अपरं पदं वर्तते, परन्तु द्वौ अपि पदौ स्वीकृत्य एव अत्र सङ्गतिः कर्तुं शक्यते, अन्यथा न कर्तुं शक्यते। अतः आदौ स्त्री इयति इत्यत्रापि विशिष्य इयति इत्यस्य रूपसिद्धिः अस्माभिः किञ्चित् चिन्तनीया भविष्यति। ततः परं प्रकृते तत्र विधिग्रहणसामर्थ्यात् अत्र या अनिष्टता प्राप्यमाणा भवति, अनापत्तिः या जायमाना भवति, तस्याः अनापत्तेः अथवा तस्याः अनिष्टतायाः निवारणं च अस्माभिः कर्तव्यं भविष्यति। समीचीनं। तदर्थं व्याख्या अनुसर्तव्या। आदौ तर्हि रूपसिद्धिमेव कथयन् अस्ति। कथयति स्त्री इयति। किं कथयति अग्रे पश्यन्तु। इदं परिमाणम् अस्याः इत्यर्थे इदं शब्दात् कः अर्थः? इदं परिमाणम् अस्याः इत्यर्थे इदं शब्दात्। तदेव सम्यक् प्रक्रिया भवद्भिः लेखनीया अथवा बुद्धौ लेखनीया, क्वापि लेखनीया। ततः परमेव अस्य विचारस्य स्पष्टता भवेत्। सर्वत्रापि तथैव कर्तव्यं भवतु। कथयति इदं परिमाणम् अस्याः इत्यर्थे इदं शब्दात्, नाम इदम् इत्यस्मात् शब्दात्
किमिदं भ्याम्बोघः इति वतुप्। का स्थितिः अस्ति? इदम् इति शब्दः पूर्वं स्त्री इत्यपि स्थापयतु। एवमपि स्त्री इति पृथक् पदमस्ति। स्त्री तदनन्तरम् इदम् इति शब्दं लिखन्तु। ततः परं किमिदं भ्याम्बोघः इति सूत्रमस्ति खलु। एतेन सूत्रेण वतुप् प्रत्ययं कुर्वन्तु। वतुप् इत्यस्य प्रत्ययस्य वत् इति अवशिष्यते। किम् अवशिष्यते? वत्। का स्थितिः जाता? इदं वत्। इदम् मकारः अस्ति। इदम् वत्। सम्यक्। यतः इदम् इति मकारान्तः शब्दः अस्ति, वयं जानीमः। ततः अग्रे कथयति वस्य घश्च, अर्थात् वतुप् प्रत्ययः खलु कृतः, तस्य पकारस्यापि संज्ञा भवति। उकारः तत्र उच्चारणार्थः किम् अवशिष्यते इति मया किम् उक्तं? वत् इति खलु अवशिष्यते। का स्थितिः जायते? स्त्री इदं वत्। अग्रे किमुक्तं? वस्य घश्च, नाम तत्र वत् इत्यत्र यः वकारः अस्ति खलु, तस्य घादेशः अपि एतेन एव सूत्रेण क्रियते। केन? किमिदं भ्याम्बोघः। एतेन सूत्रेण कार्यद्वयं क्रियते। इदं शब्दात् वतुप् प्रत्ययः, वतुप् इत्यत्र यः वकारः अस्ति तस्य घकारादेशः अपि। सम्यक्। अतः इदं स्त्री इदं घत् इति जातम् अधुना। यतः व इति व्यञ्जनं तस्य स्थाने घ इति खलु विहितः, घत् इति जातम्। अग्रे कथयति तस्य इ आदेशः। एकं सूत्रम् अग्रे स्त्रीप्रत्ययप्रकरणे पठिष्यते। आयने ईनि यः फडखजघां प्रत्ययादीनाम् इति। तेन सूत्रेण अस्य वकारस्य स्थाने इ आदेशः विधीयते। एवं खलु। अतः अत्र घकारस्य इ आदेशः सति का स्थितिः जाता? स्त्री इय अत्। किं जातं मेलनेन? क्षन्तव्यः। इदं शब्दस्तु तथैव अस्ति खलु, सोऽपि स्वीकर्तव्यः। एवमेव। पूर्वं स्त्री इदं घत् इति खलु स्थितिः जाता। तदनन्तरं घकारस्य इ आदेशः इत्युक्तं खलु। का स्थितिः जाता इदानीं? स्त्री इदम् इयत् इति स्थितिः जाता अस्ति। सम्यक्। स्त्री इदम् इयत् इत्यवस्थायाम् एकं सूत्रम् इतोपि वर्तते। अग्रे किञ्चिदिव लिखन् अस्ति, अहं समग्रम् उच्चारयन् अस्मि। इदं किमोरीष्की कथयति इति इदम ईश्, अर्थात् इदम् इत्यस्य स्थाने ईश् इति आदेशः एतेन क्रियते। ईश् अस्ति षित्। सम्यक्। तस्य इ इत्येव अवशिष्यते, परन्तु षित्वात् समग्रस्यापि इदम् इत्यस्य स्थाने अयम् आदेशः भवति। अनेकाल् षित् सर्वस्य इति परिभाषया, सा च परिभाषा पूर्वं पठिता अस्ति। का स्थितिः जाता? इदम् आरम्भात् वदामि। स्त्री इ इदमः स्थाने ईश् खलु विहितः, तस्य इ अवशिष्यते। इदं क्षन्तव्यः। स्त्री इ इयत्। ईश् विषये कथयन् अस्ति अग्रे पश्यामः। षित्वात् सर्वादेशः तदुक्तमेव। कथयति इ इयत् इति स्थिते, अर्थात् इदं स्त्री इत्यपि पूर्वं लिखन्तु, मूले स्वयमेव लिखन् अस्ति। स्त्री इ इयत् इति स्थिते यस्येति इकारलोपः। यस्येति च इत्यनेन यः इ अस्ति खलु, इदं स्थाने यः इ इति आगतः तस्य लोपः भवति। तर्हि किम् अवशिष्टं? स्त्री इयत्। एवं खलु। कथयति इयत् इति प्रत्ययमात्रम् अवशिष्यते इति। नाम इयत् इति यद् वर्तते तस्य केवलः प्रत्यय एव अवशिष्यते, तावदेव। इयत् इयत् प्रत्ययभूतः एव खलु, यतः वतुपः वकारस्यैव घकारादेशः, तस्य स्थाने एव इ आदेशः। अतः इयत् इति यद् अवशिष्टम् अस्ति तद् वतुपः सकाशादेव लब्धं वर्तते। वत् इयत्
मूलशब्दः यः आसीत् तस्य तु लोपः जातः इदम् इत्यस्य तु कुतः तस्य स्थाने ईश् इति आदेशः कृतः पुनः सः तस्य इ इति अवशिष्टः पुनः तस्य यस्येति चैतन्येन लोपः जातः एवं खलु यस्येति चेति सूत्रं यद्यपि अग्रे पठिष्यते सद्यः तेन सूत्रेण कथं लोपः अत्र कृतः तर्हि तस्य सूत्रार्थं भवन्तः अग्रे गत्वा दृष्ट्वा अपि पुनः अत्र आगन्तुं शक्नुवन्ति क्लेशो नास्ति अन्यथा सद्यः श्रोतव्यं समीचीनं तर्हि किम् उक्तवान् इयत् इति प्रत्ययमात्रम् अवशिष्यते वा न वा अग्रे कथयति उगितश्च इति ङीपि इयति इति रूपम् एवं खलु ङीपि उगित अस्ति एषः प्रत्ययः कः वतुप् तत्र मया उकारः उच्चारणार्थः उक्तः खलु न तथा न तस्य इतसंज्ञा एव अस्ति अतः उगित् सः प्रत्ययः अतः उगिदन्तत्वात् उगितश्च इत्यनेन सूत्रेण स्त्रीत्वविवक्षायां ङि प्रत्ययः भवति तच्च सूत्रं स्त्रीप्रत्ययप्रकरणे वयं पठिष्यामः किम् उगितश्च इति एवं खलु अतः तत्र ङिपि इयति इति रूपं तर्हि का स्थितिः जाता स्त्री इयति नाम एषा स्त्री इयति वर्तते अस्याः स्त्रियाः परिमाणं एतावद् वर्तते नाम इयत्ता एतावती वर्तते इति पुल्लिङ्गे इयान् इति भवति नपुंसकलिङ्गे इयत् इत्येव भवति यथा कोऽपि पृच्छति भवान् कियत् खादति अहं तु इयत् खादामि कियती बुभुक्षा अस्ति इयती बुभुक्षा अस्ति अथवा एषा स्त्री कियती अस्ति कथञ्चिदपि परिमाणविवक्षा यदि अस्ति कस्याश्चित् स्त्रियाः तदा एषा स्त्री कियती अस्ति इयती अस्ति 1 फीट् परिमिता वा 5 फीट् 2 परिमिता वा अथवा किमपि वा एतावती स्थूला वा अथवा एतावद्भारयुक्ता वा एवं कथञ्चिदपि तत्र परिमाणं कर्तुं शक्नुमः एवं खलु कथयति अग्रे अत्र विधिग्रहणाभावे स्त्री इयति इत्यत्र रेफात् ईकारस्य स्त्री इत्यत्र यः रेफात् अनन्तरं विद्यते ईकारः तस्य स्त्रियाः इत्यङ्गकार्यम् इयं स्यात् नाम स्त्रियाः इत्यनेन सूत्रेण अङ्गकार्यं किं वर्तते इयङ् इति वर्तते इदानीं स्त्री इयति इत्यवस्थायामेव अस्माभिः अत्र स्त्रियाः इति किञ्चन सूत्रं तस्य सूत्रस्य अर्थः भविष्यति ज्ञातव्यम् स्त्रियाः इति सूत्रं किं कथयति इति चेत् स्त्री इति शब्दः खलु तस्मात् शब्दात् परतः यदा अजादिः प्रत्ययः कश्चन भवति तदा तस्य स्त्री इति शब्दस्य स्थाने इयङादेशः भवति कः आदेशः इयङ् इयङः किम् अवशिष्यते इय इति अवशिष्यते तस्य एकम् उदाहरणम् अहं प्रस्तौमि स्त्रीशब्दस्य प्रथमविभक्तेः एकवचने किं रूपं भवति स्त्री द्विवचने किं रूपं भवति स्त्रियौ कथं तद् इति चेत् स्त्री औ अजादिप्रत्ययः परतः अस्ति वा न वा अस्ति तर्हि स्त्री इत्यत्र यः ईकारः तस्य स्थाने इयङ् अर्थात् इयङः किम् अवशिष्यते इय इति आदेशः भवति तर्हि का स्थितिः जायते स त ऋ इय स्त्रिय परतः औ अस्ति मेलनीयः तावदेव स्त्रियौ इति रूपं भवति तर्हि प्रकृते अपि स्त्री इयति इत्यत्र स्त्री इयत् खलु स्थितिः आसीत् स्त्री इत्यस्मात् परतः इयत् इति कः वर्तते प्रत्ययः एव खलु अस्ति प्रक्रियायाम् अस्माभिः दृष्टम् इदं शब्दात् सः प्रत्ययः विहितः आसीत् परन्तु तस्य तु लोपः जातः नाम इदम् इत्यस्य तु लोपः जातः मूलशब्दः यः आसीत् अवशिष्टः कः प्रत्ययरूपः एव अवशिष्टः
तत्रापि वकारस्य घकारादेशः, घकारस्य इयादेशः, इयादेशानन्तरं तत्र अजादित्वमेव तस्य अवशिष्टं वर्तते वा न वा? तर्हि स्त्रियाः इति सूत्रस्य कृते यद्यदपेक्षितं तत्सर्वमस्ति। स्त्रीशब्दः अस्ति पूर्वं नाम अयं तु वाक्यस्य कस्यचित् एकस्य वाक्यस्य अयं भागः कः, स्त्री इयति अस्ति, परन्तु तस्मिन् वाक्ये स्त्री इति शब्दात् यद्यपि तत् पदं तस्मात् सुप्रत्ययः आगतः भवति, सः न दृश्यते, लोपः भवति तस्य हल्ङ्यादिना, एवं खलु? तर्हि स्त्री इयति, तर्हि स्त्री इत्यस्मात् परतः इयति इत्यस्य यः इयत् यस्मात् ङीप् विहितः सः प्रत्ययभूतः एव खलु। वत् आसीत् सः, तदनन्तरं घत् जातः, तदनन्तरम् इयत् जातः, इयति परतः इदम् इत्यस्य लोपः जातः, इयत् इत्येव अवशिष्टः, तर्हि प्रत्ययभूतः एव खलु। पुनः अच अपि तस्य आदौ वर्तते, कः सः? इकारः। अतः तादृशे अजादौ प्रत्यये परतः अस्य स्त्री इत्यत्र विद्यमानस्य ईकारस्य इयङादेशः स्यात्। तर्हि का स्थितिः स्यात्? स्त्रिय इयति, स्त्रियति, स्त्रिय इयति, स्त्रियति इति अनिष्टः प्रयोगः स्यात्। सः अनिष्टः प्रयोगः यथा न स्यात् तदर्थं प्रकृतसूत्रे विधिः इति ग्रहणं कृतं वर्तते। यतः स्त्रियाः इत्यस्य सूत्रस्य अर्थं पश्यन्तु। स्त्री इत्येतस्य अजादौ प्रत्यये परतः इयङादेशः भवति इति खलु उच्यते। सम्यक्। तर्हि विधिग्रहणसामर्थ्यात् तु अत्र किं प्रतिपादितं भवति तदेव किमुक्तं पश्यन्तु। व्याख्यातारम् अधुना पश्यन्तु। अत्र विधिग्रहणाभावे नाम सूत्रे यदि विधिग्रहणं न कृतं स्यात् तर्हि तु स्त्री इयति इत्यत्र रेफात् ईकारस्य नाम स्त्री इत्यस्मिन् यः रेफात् परतः ईकारः वर्तते, स्त्रियाः षष्ठाध्याये अङ्गाधिकारे च यत् सूत्रं पठितमस्ति इत्यङ्गकार्यम् इयं स्यात्। यस्मात् प्रत्ययः तदङ्गम् इति खलु उक्तम्। तर्हि अत्रापि स्त्री इत्यस्मात् शब्दात् तत्र इयत् अथवा इयति इति प्रत्ययभूतः एव अग्रे भागः दृश्यमानः वर्तते खलु। अतः स्त्री इति अङ्गस्य इयङादेशः स्यात्। अङ्गस्य षष्ठाध्यायस्य चतुर्थपादस्य प्रथमसूत्रादारभ्य अङ्गस्य इति अधिकारः आरब्धः भवति। तर्हि इयङादेशः स्यात्। इयङादेशः स्यात् तर्हि अनिष्टं रूपं लप्स्यति मया उक्तमेव, तदेव अग्रे कथेन अस्ति। स्त्रीशब्दात् परत्वेन इयत् इति प्रत्ययस्य श्रूयमाणत्वात् इति। नाम स्त्रीशब्दात् परतः अत्र इयत् इति केवलः प्रत्ययभूतः एव श्रूयमाणः वर्तते। अतः तादृशस्य प्रत्ययमात्रस्य केवलस्य श्रूयमाणः, तत्रापि अजादिप्रत्ययः यद्यदपेक्षितं तत् सर्वम् अत्र श्रूयमाणं वर्तते। तन्मा भूत् इति एतदर्थं विधिग्रहणं कृतं वर्तते। विधिग्रहणसामर्थ्यात् तु अत्र विशिष्टः अर्थः कश्चन स्वीक्रियते यद्भोः तस्य एव अङ्गसंज्ञा यस्मात् प्रकृतिभूतात् प्रत्ययः विहितः भवति। यस्मात् प्रकृतिभूतात् शब्दस्वरूपात् प्रत्ययः न विहितः वर्तते तस्य अङ्गसंज्ञा न। यथा अत्र स्त्रीशब्दात् वतु प्रत्ययः विहितः वा? न खलु। प्रकृते तु इदं शब्दात् वतु प्रत्ययः विहितः। आम्, संयोगवशात् प्राप्तः वर्तते अत्र वतु प्रत्ययः परतः, यस्मात् इयत् इति लब्धः वर्तते। अतः एतादृशस्थलेषु इयङादेशाख्यम् अङ्गकार्यम् अनिष्टं न स्यात् तदर्थं विधिग्रहणं कृतं वर्तते। अस्मिन् विषये अन्याः अपि विचाराः अत्र वक्तव्यः वर्तते, विशेषाः ज्ञेयाः वर्तन्ते, तद्वयम् अग्रिमे पाठे ज्ञास्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते, अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्य अस्य तत्र 17 पाठः सम्पन्नतां गतः।